कुजं सौम्यं गुरुशुक्रशनेश्चरं राहुकेतुञ्च सततं नमामि ग्रहनायकं ग्रहाणामादिरादित्यो लोकरक्षणकारकः विषमस्थानसम्भूतं पीडां हरतु मे रविः। ॐ रोहिणीशस्सुधामूर्तिः सुधागात्रसुधासनः विषमस्थानसम्भूतं पीडां हरतु मे विधुः। भूमिपुत्रो महातेजा जगतां भयकृत् सदा वृष्टिकृद्वृष्टिहर्ता च पीडां हरतु मे कुजः। ॐ उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः अनेकशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रभुस्ताराग्रहाणाञ्च पीडां हरतु मे भृगुः। सूर्यपुत्रो दीर्घदेहो विशालाक्षशिवप्रियः मन्दचारः प्रसन्नात्मा पीडां हरतु मे शनिः। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः अतनुश्चोर्ध्वकेशश्च पीडां हर्तु मे शिखी। अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। आदित्याय च सोमाय मङ्गलाय बुधाय च गुरुशुक्रशनिभ्यश्च राहवे केतवे नमः। आदित्यादिनवग्रहदेवताभ्यो नमः। तव पादारविन्दयोः अनन्तकोटिप्रार्थननमस्कारान् समर्पयामि।